अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजम् पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये जाग्रत्स्वप्नसुषुप्तिवीचिनिदयक्षोभस्य योनास्वदं यस्मिन्नस्य उमेध्ययं सुरनरप्रायः प्रपञ्चोऽखिलः यस्मिन्नव्यवहार्यायेदो न सन्दृश्यते सोऽयं ज्ञानघनश्चकाशनिवलः कैवल्यतेजोमयः यश्चैतन्यगणस्य एव गुणैरावेष्टितः संविशन् नानारूपविभेदवेषरचनाः सद्वासनामोहितः बाह्यं स्वात्मनर्थमप्यनुभवन् लीनः सुषुप्तो क्वचित् कालेनात्मनिदाद्वितीयते कश्चित् तुरीयां स्थितिः माण्डूक्योपनिषदि तृतीयः खण्डः तत्र चतुर्थः मन्त्रः। ॐ सुषुप्तस्थानो प्राज्ञो मकारस्तृतीया मात्रा रविर्वा विनोदिहायगुं सर्वमपीतिश्च भवति यदेवं वेद। प्रथम द्वितीयपादयोः तत्र प्राज्ञ वैश्वानर तैजसोः भावना कार्या इत्युक्तम्। इदानीं तृतीया मात्रा मात्रारूपम् अक्षरम् इत्यर्थः मकारः। तत्र प्राज्ञबुद्धिः कार्या प्राज्ञदृष्टिः विधेया। यथा वैश्वानरदृष्टिः उकारे विहिता तैजसदृष्टिः वैश्वानरदृष्टिः अकारे विहिता तैजसदृष्टिः उकारे विहिता तथा अत्र मकारे प्राज्ञं भावयेत्। प्राज्ञः प्रकर्षेण ज्ञः इति प्राज्ञः, प्रकृष्टः ज्ञः इति प्राज्ञः। अत्यन्तम् उत्कृष्टं ज्ञानम् अत्यन्तं प्रकृष्टं नाम पूर्णरूपेण ज्ञानमयमेव इत्यर्थः। ज्ञानं विना अन्यत् तत्र न भवति। यथा शर्करायां शर्करां विना खण्डे अन्यत् किमपि न भवति, एवं लवणघने लवणं विना अन्यत् किमपि न भवति। तथा ज्ञानघने अस्मिन् ज्ञानं विना अन्यन्न भवति। तथा दृष्टिः विधेया। सत्यं तत्र तु स्वप्नकाले एव सर्वोऽपि व्यवहारः ज्ञानरूपेण भवति। तत्र भौतिकरूपेण पदार्थविशेषः एव न भवति, ज्ञानमेव तत्र। अत्र तु ज्ञानमिति चेत् सामान्यं विषयकं ज्ञानमपि न, परज्ञानं परमपुरुष एव। यतोहि तस्मिन् एषः लीनो भवति। लीनो भवति इति चेत् कथं? निद्रायां सुषुप्तौ स्वामपि न विजानाति तथा लीनो भवति। नाम लयस्थानरूपेण तस्मिन् मकारे प्राज्ञस्य भावनां कुर्यात्।
अनुसंधानं कुर्यात् उपासनं कुर्यात्। किमर्थमिति चेत् तद्भक्ति मितेः अपीतेर्वा तत्र मितिः भवति। मितिः इति चेत् इयत्ता परिमितिः, इतना ही है, ज्ञान के बिना कुछ नहीं। भगवान ही है, परमात्मा ही है, होना तो उसमें ही लीन होना सुषुप्ति में, और कहीं लीन हो जाता हो नहीं बोल सकते, क्योंकि और कुछ भी लीन लय का स्थान ही नहीं है। मुझे जागृत अवस्था में और किसी में इच्छा हो सकता है, धन कनकादि वस्तु वाहन आदि में, स्वप्नावस्था में और किसी में रति मन्मथादिवत् विद्यमानानां कृते बुद्धिः तत्र भवितुमर्हति, तत्तादृशज्ञानमपि सः प्राप्नोति कामुकः। परन्तु सुषुप्तिस्थाने अन्यत् किमपि न भवति लीनं भवितुं, विद्यमानं तदेव। नाम यत् सत्यं तत्त्वं तदेव तदवस्थायां भवति। सुषुप्त्यवस्थायाम् अन्यत् सर्वमपि सत्यमिव ऋतं तत् केवलम् अनुभूयमानमिव भवति, न भवति। अतः स्पष्टयति तस्मिन्नेव इयत्तिः परिमितिः परिच्छेदः परिच्छिन्नता भवति। मितेः परिच्छिन्नत्वेन अपीतेर्वा लयः अपीतिः आसमन्तात् अप्ययः तदेव अपीतिः लयः। अतः स्पष्टयति मितेरपीतेर्वा मिनोति हवा इदं सर्वम्, इदं सर्वमपि अन्तः गमयति, मिनोति लयं करोति। इदं सर्वमपि मिनोति हवा, हवा इत्येतत् प्रसिद्धो हा, मिनोति वा इति एवकारार्थे, मिनोति एव लयं करोत्येव। यः सुषुप्तस्थाने भूत्वा मकारे प्राज्ञबुद्धिं कृत्वा अनुसन्धानं करोति, तत् लयस्थानं तदेकमेव विद्यमानम्, अन्यत् किमपि लयस्थानमेव न इति परिच्छिन्नत्वेन रूपेण इदमेव इति अवज्ञाय अनुसन्धानं कुर्वन् सर्वमपि जगति तदेव विद्यमानं तस्मिन्नेव लीनं कृत्वा भावयति। और कुछ है ही नहीं तो उसमें ही करना है, तद्विना अन्यत् किमपि न भवति। अतः तस्मिन्नेव लयः भवेत्। न केवलं मम परितः विद्यमानस्य सम्पूर्णस्य प्रपञ्चस्य तस्मिन्नेव लीनता इति संभाव्य यः अनुसन्धानं कुर्वन् प्रणवस्य एतस्य उपासनं करोति तत्तादृशः सः यत् अपीतिश्च भवति, सः पूर्णरूपेण लीनोऽपि भवति, पुनर्नायाति तथा लीनो भवति। अपीतिश्च भवति य एवं वेद, यः एवं वेद, एवं रूपेण उपासनं कुर्वन् अनुसन्धानं करोति सः अपीतिः भवति, पूर्णरूपेण लयं प्राप्नोति। अन्यथा वारं वारम् आगच्छति वासनानुगुणम्। अतः अपीतिश्च भवति। और सुषुप्ति अवस्था में अच्छी तरह से जिसको नींद आ गया, बार बार बीच में नहीं उठे तो डिस्टर्ब नहीं होगा, सम्यक लयः भवति।
स्पष्ट है, उसके अलावा और कुछ है ही नहीं, मार्ग ऐसा समझ में आ गया तो उसमें मजा आएगा, उसमें रह जाएगा। नहीं मैं सो जाऊंगा तो क्या होगा, मुझे तो अमेरिका जाना है, मुझे तो वहाँ करना है, मुझे ये करना है, मुझे इतना पैसा कमाना है, इतना सुख भोगना है, तो अच्छा सो भी नहीं पाएगा। यहाँ एतदेव एतद्विहाय अन्यत् किमपि नास्त्येव इत्येवं रूपेण स्पष्टं भावयति। तत्तादृशस्य कृते कदापि टेन्शन् न भवति। व्यवहारादिकं केवलं शरीरादिपरिरक्षणार्थं पुत्रपौत्रादीनां च एतेषां किञ्चित् दायित्वनिर्वहणार्थं, उसका भी हम क्या करेंगे, उसको करने वाला वही है, तो हमारा दायित्व निर्वहन हमें करना है। पुजारी समझेगा मैं ही भगवान को खिलाऊंगा तो ही उनको तो भोजन है, ड्रेस है, ये है, मैं ही चला जाऊंगा, कुछ भी नहीं है, ऐसा समझ के वहाँ जाके सेवा करेगा तो ये टेंशन में रहेगा, उसको कुछ नहीं होगा। तत्कृते तो एतत् किमपि नापेक्षितम्, अस्माकं थाल, अस्माकं नित्यपूजा, अस्माकं समर्पणम् एतत् किमपि नापेक्षितं, परन्तु अस्मत्कृते तेन अनुगृहीतम्, अतः वयं कृतज्ञताभावेन प्रत्यहं तत्कृते अस्मद्दायित्वमिति मत्वा अर्पयामः, तेन अस्मत्कृते टेन्शन् न भवति। अन्यथा तो पूर्णरूपेण त्रस्तः भवति। अतः सुषुप्तिं विना अन्यत् लयस्थानमेव नास्ति परमपुरुषस्य अनुसन्धानार्थम् इति सम्यक् विज्ञाय यः तस्मिन् लीनो भवति सः तु उत्तमम् अत्यन्तम् आनन्दमयं निद्रादिकम् अवाप्नोति, लयं प्राप्नोति इत्यर्थः। तो ही वो बोल सकता है सुखमहमस्वाप्स्वम्, तो बहुत अच्छी तरह से नींद किया हूँ आज, मैं तो वही बहुत अच्छी तरह से ही नींद करता हूँ, आज बोलने का जरूरत नहीं पड़ेगा। ऐसे अभ्यासः एव तादृशः। नहीं तो बार बार एक दिन छोड़ के दो दिन छोड़ के 3 दिन में टेंशन ही आता रहता, न मैं डिस्टर्ब होता रहता, अस्तव्यस्तो भवति। यः एवं वेद सः अपीतिश्च भवति, सम्यक् परमपुरुषे लीनश्च भवति, लीनः भवत्येव। अनुसंधाने भी नाम बोलते हैं ना, कभी कभी ध्यान में चला गया, मेडिटेशन में चला गया तो लीन हो जाता। कोई बोलते हैं ये बहुत अच्छी तरह से ध्यान करवाता है, नाम सः यथा उपदिशति वक्ति अनुसंधान प्रकारं च निरूपयति तथा अनुसंधानं कर्तुं येषः प्रयत्नरतः भवति चेत् एवमेव तस्मिन् लीनोऽपि भवति। यथा अत्र उपनिषदि भगवता उपदिष्टं वैश्वानरबुद्धिः कार्या, तैजसबुद्धिः कार्या, प्राज्ञबुद्धिः कार्या, एवं रूपेण अनुसंधानं निरन्तरं कुर्वन् प्रणवस्य अनुसंधानं यः करोति सः यस्मिन् कस्मिन्नपि विषये पूर्णरूपेण लीनो भवति, अवगच्छति, प्रापयति, प्राप्नोति च। अतः तत्कृते कदापि तनाव इत्युच्यमानं, स्ट्रेस् इति उच्यमानं संतापादिकं किमपि कदापि न भवत्येव। अपीतिश्च भवति य एवं वेद, तदत्र सुबोधिनी भाष्यम्।
गोपालानंद स्वामी चरणानां। सुषुप्तस्थानः प्राज्ञः मकारस्तृतीया मात्रा, मकारः तृतीया मात्रा, मकारे प्राज्ञं भावयेत् इति यावत्। मकारः तृतीया मात्रा, सा प्राज्ञरूपः मात्रा विशेषः। अतः स्पष्टयति प्राज्ञं भावयेत्, प्राज्ञं तं परमात्मानं ज्ञानघनं तं भावयेत्, तस्य भावनां कुर्यात्, तस्य अनुसन्धानं कुर्यात्। तत्निमित्तं समानगुणयोगञ्च आह। किमर्थं? मकारे प्राज्ञबुद्धिः, प्राज्ञे ज्ञानं विना अन्यत् किमपि नास्ति। तत्र इयत्ता परिमितिः मितेरपीतेर्वा मिनोति हि प्राज्ञः जाग्रदवस्थं स्वप्नावस्थं च तादात्म्येन। मिनोति लयं करोति। किं? जाग्रदवस्थामपि लयं करोति, स्वप्नावस्थामपि लयं करोति। जाग्रदवस्थायां भौतिकरूपेण पदार्थाः उपलभ्यन्ते, भोगार्थं धावति, गृह्णाति, करोति, अनुभवति। स्वप्नावस्थायां भौतिकरूपेण पदार्थाः न भवन्ति, स्वाप्निकाः पदार्थाः ज्ञानरूपाः कल्पिताः भवन्ति। तद्दत् यथा भौतिके अनुभवति तथैव अनुभवति, केवलं स्वयम् अनुभवति। स्वप्न अनन्तरं तस्य पुनः उपलब्धिर्न भवति। परन्तु अत्र न जाग्रत् न स्वप्नः, जाग्रदवस्थायाः अपि अनुभवो नास्ति, स्वप्नावस्थायाः अपि अनुभवो नास्ति। तयोः द्वयोः अपि लयः भवति। इयत्ता परिमितिः, ज्ञाने एव अवसानं। परमात्मनि एव ज्ञानम् इत्युक्तम्। एतत् सर्वं ज्ञानं तु विज्ञानं, विषयकं ज्ञानं विज्ञानं, तत्तु ज्ञानम्। अतएव प्रकर्षज्ञः इति प्राज्ञः इत्युक्तम्। तत्र स्वप्न जाग्रतोः द्वयोः अपि लयः भवति। मिनोति ह वै, मिनोति हि प्राज्ञो जाग्रदवस्थं स्वप्नावस्थं च तादात्म्येन। तादात्म्येन नाम अभेदेन, तदपि न भवति एतदपि न भवति, तथा तत्र लयो भवति। नाम प्राज्ञात्मा एव भवति। जाग्रदपि सुषुप्तिरूपो भवति, स्वप्नोपि सुषुप्तिरूपो भवति। नाम उभयमपि लीनं भवति। सुषुप्तिः इत्यस्यैव लयः इत्यर्थः। क्या हुआ भाई? एक कंपनी था ना, वो तो सुषुप्ति में चला गया। बोलते हैं, व्यवहार में भी है। जैसे अर्थ कहा लय हो गया। इधर थोड़ा आगे जाएंगे तो वो भगवान में चला गया। नाम कारणे लीनम् इत्यर्थः। लीनं भवति, प्राज्ञे लयं प्राप्नोति, परमपुरुषे लीनं भवति। अतः सुषुप्तिः स्वप्नजाग्रतोः लयस्थानं, लीनस्थानम्। अतः स्पष्टयति मिनोति स्वप्नजाग्रतोः द्वयोः तादात्म्येन स्वात्मनि। यही है, मकार में अकार और उकार दोनों लीन हो जाता है। आ उ माँ में आ और ऊ दोनों मिल गया, उसके साथ मु नाद भी आ गया। और क्योंकि वो मकार है, वो तृतीय अक्षर है। तृतीय अक्षर है तयोः द्वयोः अकार उकारयोः मकारे लयः। अतः स्पष्टयति एवं अकारो
अकारोकारौ हि मकारो मिनोति। हि यतः अकारोकारो मकारः मिनोति लयं करोति, तथा वैश्वानर तैजसोः प्राज्ञे लयः मिनोति। प्रणवस्य मकार अवधित्वात्, प्रणवः मकारेण सीमान्तो भवति। ओम इत्यत्र आ उ म मकारेण मकार अवधिः एव प्रणवः, अग्रे तु नादः। अतः तं पृथग् रूपेण उक्त्वा चतुर्थमात्रा इति नोच्यते, तुरीयम् इत्युच्यते। त्रिभिः भिन्नरूपेण उपपाद्यते तम्। प्रणवस्य मकारावधित्वात् अपीतिः अप्ययः नाशः, अपीतिश्च भवति नाशश्च भवति। अकार उकारयोः नाशो भवति, मकारः भवति। मकारे अकार उकारौ लीनौ। आ उ इति ज्ञायते वा तत्र इति न ज्ञायते, ये ऐक्यं प्राप्नोति। भवति किं केवलं मकारः। मा इति उच्यमाने तु भवत्कृते आ उ इत्यनयोः श्रवणं तु न भवति, परन्तु तयोः द्वयोः लयः जातः। कथं तयोः जातः इति चेत् एकात्मतां प्राप्तः, एकात्मतां प्राप्तः, अतः न ज्ञायते। स्वप्न सुषुप्त्योः जाग्रत् स्वप्नयोः सुषुप्तौ लयः भवति, परन्तु जाग्रत् एवं स्वप्नः इति उभयमपि तत्र ज्ञातं भवति वा इति चेत् न ज्ञातं भवति। ऐकात्म्यं प्राप्नोति, सुषुप्तिरूपतामेव प्राप्नोति, नाम आत्मरूपतामेव प्राप्नोति, भगवत्तत्त्वरूपतामेव प्राप्नोति इत्यर्थः। देखिए पंक्ति को, अपीतिः अप्ययः नाशः सुषुप्तौ हि अस्तं गच्छतः। सुषुप्तौ अस्तं गच्छति, नाम रूप उभयमपि न भवति। आ उ इति शब्दोऽपि न भवति, आ उ इति तस्य रूपमपि न भवति, तथा लयः। म इत्यत्र आ उ न भवति, आ इत्यत्र उ भवति, उ इत्यत्र आ भवति, तस्य अंशः भवति अक्षरे। आ इत्यत्र उ भवति, उ इत्यस्मिन् किञ्चित् कश्चन भागः अकारस्य भवति, परन्तु मकारे आ उ इति अनयोः द्वयोः अपि अक्षरयोः रेखोपरेखा विन्यासश्च न भवति। मकारो भवति, लयं प्राप्नोति, मकारात्मतां प्राप्नोति। उसको अलग ही है ऐसा भी नहीं दिखाता। ऐसा लय वही ना, नाम रूप विभाग अनर्ह ऐक्यम, सृष्टि वही है, नाम रूप विभाग अर्हता है ना। एवं प्रणवे मकारो ही अवसान भूमि। प्रणवे मकारः अवसान भूमि, सुषुप्तिः जाग्रत् स्वप्नयोः अवसान भूमि, अवसानं प्राप्नोति, परन्तु तत्र अंशो अस्ति वा ज्ञायते वा इति न ज्ञायते। नाम रूप विभाग अनर्ह अवस्था सा। स्वप्नस्य नामापि न भवति, रूपमपि न भवति, जाग्रतः नामापि न भवति, रूपमपि न भवति, केवलं ज्ञानघनरूपं भवति तत्। अतः अपीतिः तत्र प्राज्ञावस्थायां, सुषुप्त्यवस्थायां। मकारो हि अवसानभूमिः विनोति हवा इदं सर्वं य एवं वेद। यः एवं रूपेण जानाति उपास्ते सः इदं सर्वं विनत्ति, विनोति, विनोति परिच्छिन्नति। जो इस रहस्य को जान लेता है तो वो पूरा प्रपंच को इदम् इत्थम् एतादृशम् एतावत् इत्येव विज्ञाय उपपादयितुं समर्थो भवति, ज्ञातुं समर्थो भवति, अवगमयितुमपि समर्थो भवति। मास्टर हो जाएगा।
हाँ ये आदमी इतना ही है, ये आदमी इतना ही है, ये क्या लविंगिया इतना ही है, इतना स्पष्ट हो जाता है। सएव शिक्षक, सएव मास्टर आचार्य, एवं आचार्यताम एतेपि यथा प्राप्नुयुः तथा करोति इयम् उपनिषत्। प्रपंचज्ञानमेव न भवति चेत् ब्रह्मज्ञानं कथं भवति? यः अकार उकारयोः परिमितिं विज्ञाय मकारे प्राज्ञे विश्वतैजसोः द्वयोः अपि अवसानं लयं तादात्म्यताञ्च अवगच्छति, तद्विज्ञाय एव प्रणवोपासनं कुर्वन् भवति। तत्तादृशस्य कृते इदं जगत् एव, जगति विद्यमानं प्रत्येकं वस्तुतत्त्वमपि इदम् एतावदेव इयदेव इत्येवं रूपेण इयत् परिच्छिद्य परिच्छिद्य स्पष्टरूपेण अवगन्तुं प्रभवति। किमपि वा भवतु, विश्वमेव भूलोकः एतादृशः एव एतावदेव, भूर्लोकः एतावदेव एतादृश एव, नरकलोकः एतादृशः एतावानेव, अमेरिका इतना ही है वो ही है, ऑस्ट्रेलिया एतावदेव एतादृशमेव, आफ्रिका एतादृशमेव एतावदेव, ये मानस आ तो इतलू ज छे एम ज छे, ये चीज इतना ही है, इसका यही है वैल्यू। किमपि वा भवेत्, धन कनक वस्तु वाहनादिकं स्थानं विद्यमानं भोगवस्त्वादिकं भवनादिकं तनुभुवनादिकं सर्वमपि इयत् एतावत् एतादृशमेव इति परिच्छिद्य अवगन्तुं प्रभवति। तत्तादृशः यः सुषुप्तौ जाग्रत् स्वप्नयोः लयम् अवगच्छति, प्राज्ञे विश्वतैजसोः ऐक्यम् एकताञ्च अवगच्छति, मकारे अकार उकारयोः लयञ्च अवगच्छति, एवञ्च प्राज्ञस्य उपासनं कर्तुं प्रभवति प्रणवेन। तत्तादृशः एतादृशं सामर्थ्यं प्राप्नोति, परिच्छिनति, विनोति, जानाति इत्यर्थः। सर्वमिदं परिच्छिनति, कोई भी चीज़ लेके आई है उसके विषय में वो इतना ही है ऐसा बोल पाए, मास्टर हो जाएगा, विश्वज्ञानी नव सर्वज्ञो भवति इत्यर्थः। मुक्तः अतएव सर्वज्ञः, उसको क्या जान, वो क्या जानता है ऐसा नहीं बोलते, वो सब कुछ जानता है। यद अस्य अपीतिश्च भवति, एतस्य कृते उतना ही नहीं, अपीतिश्च भवति, लयः भी भवति, कस्य दुःखस्य। मैं बोला ना तनाव कभी भी नहीं होगा। जिन्होंने सुषुप्ति को ऐसा अच्छी तरह से समझ लिया, उसको जागृत स्वप्न में होने वाला दुख होगा ही नहीं। भाई बोलते हैं ना, अच्छा नींद कर लो ये सब चला जाए, अच्छा नींद कर लो તમારો डिस्टर्ब तनाव दूर થઈ જાય, परंतु वही नहीं आता है, क्योंकि जागृत स्वप्नों को दोनों को अच्छी तरह से समझा नहीं है। अकार उकार परिज्ञानं नाभूत, विश्वतैजसोः ज्ञानं नाभूत, अतः प्राज्ञज्ञानं न भवति। प्राज्ञज्ञानाभावात् परमात्मज्ञानाभावात् परमात्मनः कारणत्वज्ञानं नाभूत, परमात्मनि एव सम्पूर्णस्य विश्वस्य लयः। अहमपि तत्रैव लीनो भवामि इत्याकारकं सायुज्यं प्राप्नोमि, मोक्षं प्राप्नोमि इत्याकारकं परिज्ञानं नाभूत। इसलिए तनाव है, दुख है।
यहाँ प्राज्ञज्ञानं प्राप्नोति, मकारज्ञानं प्राप्नोति, प्रणव स्वरूपज्ञानं प्राप्य तस्य उपासनं करोति, तत्कृते दुःखक्षयः निश्चितः। अतः अपीतिश्च भवति, दुःखक्षयो भवति। अतः दुःखक्षयार्थमपि प्रणवोपासनं कर्तव्यं। दुःखक्षयार्थमपि अध्यात्ममार्गः एक एव आश्रयणीयः। अन्येन केनापि मार्गेण दुःखक्षयो न भवति। प्रत्युत विरुद्धः दुःखस्य आधिक्यमेव भवति। देखने के लिए लगता है मुझे आज लाख रुपया मिल गया तो मुझे तो बहुत खुश हो गया। कब तक वो खुश है? वो लाख क्षीण होने तक खुश है। अथवा उससे दूसरा कुछ खरीद के उससे दुख आ गया तब उसका पता चलेगा। अतः प्रपंच सुखादिकं निखिलमपि सीमितमेव। परमपुरुष सुखमेव सुखं, ब्रह्मज्ञानमेव सुखं, तदेव लयस्थानम्। सुषुप्तस्थानो प्राज्ञो मस्तृतीया मात्रा मितेरविधेर्वा विनोति हवा